श्रीमात्रे नमः अगजाननपद्मार्गं गजाननम् अहर्निशम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे श्रीमहागणपतये नमः गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः अस्मद्गुरुचरणारविन्दाभ्यां नमः पीताम्बरं करविराजित चक्रगौमोदकीं सरसिजं करुणासमुद्रं समुद्रं राधासहायमतिसुन्दरमन्दहासं वातालये समनिशं हृदि भावयामि सान्त्रानन्दावबोधात्मकम् अनुपमितं काल् कालदेशावधिभ्यां निर्मुक्तं नित्यमुक्तं निगमशत सहस्रेण निर्भास्यमानम् अस्पष्टम् दृष्टमात्रे पुनरुरु पुरुषार्थात्मगं ब्रम्मतत्वं तत्तावत्वाधिसाक्षादे गुरुपवनपुरे हन्तभाग्यं जनानाम। दश्चकं अरवत्तिनाल। गोपी नाम बगवतह समीप घमनम। गोपी जनायक दितं नियमा बस मारोत्सवं त्वमदसाधयितुं प्रवृत्तः सान्त्रेण चान्त्रमहसा शिशिरीकृतासे प्रापूरयो मुरलिकां यमुना वनान्ते सम्मोर्चनाभिरुदिदस्वरमण्डलाभिः सम्मोर्चयन्तमखिलम् भुवनान्तरालं त्ववेणुनाथम् उपकर्ण्य

वेणुप्रणादमुपकर्ण्यकृतार्थभूषाः त्वामागताननु तदैव विभूषिताभ्यः ता एव शमृरुचिरे तव लोचनाय हारं निदम्बभुवि काचन धारयन्ति काष्ठीं च कण्ठभुवि समागदा त्वां काचित्कुचे पुनरसज्जितकञ्जुलीका व्यामोहितः परवधूविलक्ष्यमाणा त्वामाययौ निरुपमप्रणयाधिभार राज्याभिषेखविधये कलशीन्दरेव काशी गृहात् किल निरेतुमपारयन्त्यः

అరవత్తి నాంగ దశకం శ్రీ గోవిందపట్ాభిషేకం ఆలోక్య శైల ధరణాదిస్తవ గోపల విశ్వేశ్వరం థ్యామత్య విశ్వే నంజ్జామన్ వృక్షన్ గోధితో నిర్ గతితో నిజాయ వర్గాయ తా ప్రభావ

से कस्तस्वाम सुरभिवी गोविंदनामाकित मप्यषि ऐरावत पकृत दिव्य गंगा पात्र चातहर्ष गोविंद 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 गोवंद गोविंद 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 जगत् त्रयेशे जगत् त्रयेशे त्रय गोकुलेषे तदा बिशक्ति सदि गोपा वाटत नाकेपि वैकुंठ पदे तेलभ्याम सियं प्रभो प्रबीते बवद प्रभावात कदाचित यमुनम प्रभाते स्नायं पिता वारुण पुरुषेण नीतस्तमाने तुमका पुरीं त्वं तांबारुणीं कारणमत्य रूपक ससंप्रमं तेन जलादिपेन प्रभूजितस्त्वं प्रदिगृह्य ध्राता तं उपागतस्तक्षणमात्मदेहं पिता वदत्तच्चरितं हरिं विनिश्चित्य भवन्तमेतान् भवत्पदालोकणभक्तदृष्णान् निरीक्ष्य विष्णो परमं पदं तद् दुरापमन्यस्त्वमधितृशस्तान् स्फुरत्परानन्दरसप्रवाह प्रपूर्णकैवल्यमहापयोधौ चिरं निमग्ना कलुगोपसङ्गाः त्वयैव भूमन् उन्हरुत्र तासे देवकुत्रावतारे बाधा दर्शितं भक्तिबाजः तदिका पशुपरुपि तम्कि शाक्षात्परात्मा परात्मा निवासिन పాకి మాప్య సర్వ్ర గోవిందనామ సంగీతం గోవింద గోవింద గోవిందారాయణిల గురు భగవన్ నమస్తే